ஹரி ஓம்ீமாப்பிரியவா போச்சி போச்சி பாத்திரவிந்தசதம் மகிம்னவந்த மதனபரிபந்தி பிரணய பிரபுர்ணே மானோபி கதமக श्रीकाञ्ची विकृतिरसिके गोभिमनसो गोबिमनसो जल्पा गयति मा कलग्राही बौरन्दरपुरवनिवल्लवरुचां पल्लवरुचा यानां अरुणमगसाम् आतिमगुरुः ಸೇ ಬೂಗ ಸಬಗ ದಿಸಿ ದಿಸಿ ಪ್ರಸರ್ಪನ್ ಚರಣ ಕಾಕ್ಷ ಶರಣಕಿರಣಿಮರಳೀನಾ ಯಾಪ್ಯಸನಕೂಲಗುರವೇ ದರಿ ವ್ಯಕರಸುರೋದ್ಯಾನ ದರವೇ तमस्काण्ठप्रौढे प्रकटनतिरस्कारपडवे जनोऽयं कामाख्याका चरणनलिनाय स्पृहयते वहन्ती सैन्दुरीं सरणिमवनं रामभुरी पुरन्द्री सीमन्दे कविकमलबालार्कसुषमा यी सीमन्दिन्याः सनतडनिचोलारुणपडी विपान्दी कामाक्ष्या का पदनलिनगान्धिर्विजयते प्रणम्रे भूदश्य प्रणयकलगत्रस्तमनसः स्मराराते सूडा वियदिगृहमेति हिमकराः ययो ययोशान्त्यां गान्ति वकति सुषमाभिच्छरणयोः दयोर्मे कामाक्ष्याकृतयमपतन्त्रं ययो पीडायन्ते विपुतमुकुटीर्णां पडलिका ययोसौदायन्ते स्वयमुदयबाजो पणितयग ययोर्दासायन्ते सरसिजभवात्या चरणयोः दयोर्मे कामाक्ष्या दिनमनोवरिवर्धहृदयं नयन्ती सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ति लौहिद्यं नककिरणसन्द्रार्तकसिता कवीन्द्राणां हृत्कैरव विगसनोद्योगजननी स्फुरन्ति कामाक्ष्याः चरणरुषिसन्ध्या विजयते विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तानं रे वयश्चैव प्रौढा चितिलयति या प्रेमकलह प्ररोहं कामाख्याः चरणयुकलिसा विजयते सुबर्व स्त्रीलोला అక పరిచితం సత్పద కులైహి స్పురల్లక్షారాకం తరుణ తరణి జ్యోతి రరుణైహి 普తం గాంత్యం బోబిహి విస్ృమర మరంతై సరసిజైహి bidatye kamaakshya saha charana रजसंसर्गेऽपि स्थितम् अरजसामेव हृदये परं रक्तत्वेन स्थितितमभि विरक्तैकचरणम् अलभ्यं मन्ताना तततभि ता सदा मन्दकथिता कामाख्यागा शरणयुगमाचर्यलहरी जटालामञ्जीरस्फुरतरुणरत्नां सुनिकरैः मध्ये न करुषिजरेकाङ्कबयसा जगद्रानं कर्तुं मम जननिकामाक्षि नियतं दवच्छर्यां तत्ते पातो जयुकली ತುಲಾ ಕೋಡಿ ತ್ವಂತ್ವ ಗ್ವನಿತ ಪನಿತ ಭೀತಿ ಸೋಹೋ ವಿನಮ್ರಂ ಕಾಮಾಕ್ಷಿ ವಿಸೃಮರ ಮಗ ಪಾಡಲಿತ ಯೋಹೋ ಕ್ಷಣಂ ವಿನ್ಯಾಸೇನ ಶಬಿತ ತಮಶೋರ್ಮೇ ಲಲಿತ ಯೋಹೋ ಮೂರ್ತಾನಂ ಪುರ ಕರ ಪುರಂದ್ರಿ ಚರಣ भवानी दृह्येतां भवणि पिडिदेव्यो मम मुहुः तमोव्यामोहेभ्यस्तव जननि कामाक्षिचरणौ ययोर्लक्षाबिन्दुस्फुरणतरणा दूर्जडि जडा कुटीराचोणाङ्गं वहति वपुरेणाङ्गकलिका ಪವಿತ್ರ ಗುರ್ುರ್ನ ಪದತ ಲಭು ಪಾಡಲರುಚ ಪರಾಕಾಸ್ ಪಾಪ ಪ್ರಶಮನ ದೂರಿಣ ಪರಶಿ ಕಣಂ ಲಬ್ಧು ಎೇ ಸಾಿ ಪಿವಸಾ ಬಳಂತೋ ವ್ಯಾಧನ್ ವಂದ್ಯಕಮಕಿ ಕಾ ವಾಸ ವಿನಮ್ರ ಬಲಾರ್ನಗರುಪರಿವೃತೆ ವಿಡಮ್ರಸ್ವರ್ನಿ ವಿಗಚ ಕಚ ಕಾಂಬುತುಲೇ ಸ್ಫುರದ ಕಾಕ್ಷಿ ಸ್ಫುಟತಲಿತಬಂಧುಗಸು ತಡಿ ಗಾಯಂತೆ ಕಿರಣ ಸರಗ ಸತ್ವೆ ಸಹ ಪ್ರಸೃಮರಸೋಜೆ ಪ್ರತಿ ನಿಸರ್ಗಾಕ್ರಾಮಿತಜನಮೂರ್ತಮಿ ಕದಂಕಾರಂ ಮಾದಗ ಕದಯ ಪದ ಬದಸ್ತವ ಸಂ ಕಾಕ್ಷಿ ಪ್ರಕಟಯದಿ ಕೈವ್ಯಸರಣಿ ಚೋನು ಜನಿತ ಪರಮನಳಿ ವಿಗವ್ಯಾಸ ಕೋ ವಿಫಲಿತ ಜಗಜ್ಜಾಕ್ಷಕರಿ ಮಣ ಪೂರ್ವತ್ರ ಕಾಕ್ಷಿ ತರಸ ತಮಸ್ಕಾಂಠ್ರೋಹೀ ದವಚರಣತೋಜ ರಮಣ ಪ್ರೇಮುನ್ಮಣಿಕ ನೀಲೋ ಬಲಮಕಕ ಬಯೋ ದೌರಿಂ ಕದ್ಬ್ಹಿ ನೇಹ ಕಿರಣ ವೇನೇರ್ದವಲಿತೇ ಸ್ಪುಡಂ ಗುರ್ವಾಣಾಯ ಪ್ರಬದ ಚಲ ದೌರ್ವಾನčilಸಿಕಾ বিতರ್ಕಂ ಕಾಮಾಕ್ಷ್ಯಾಕಾ ಸದತಮರುಣಿಂ ನೇ ಶರಣಯೋಹೋ ಸಿವೇ ಪಾಸಾಯೇತಂ ಅಲಗುಣಿತಮ ಕೂಬಗುಹರೇ

निसक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टं सुैः अतरमिव रम्यैर्त्विजगणैः शिवे वक्षो जन्मत्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षी प्रणदचरणं नौमि चरणं मस्या संसज्जन्नमुषि परिबन्दिप्रणयने நசர் பிரே குல காலா சபலே நகச்சா ததி வயசி தே வைதூமருஷா பிரச்சாரம் காமாட்சி பிரசுரதி பார்த்த சுசாக்கடுதாஜனித்த महान्दं सन्तापं मदनपरिबन्दिप्रियतमे क्षणाते कामाक्षि त्रिभुवनपरितापहरणे पडीयां संलप्स्ये पदकमलसेवामृतरसम् ययो सान्द्यं रोषिकी सततमरुणिं निःस्पृहयते ययो सान्त्रिगान्तिः परिबदति दृष्ट्वा न करुचिं ययो बाहोत्रेकं पिबडि सदि भक्त्या किसलयं मृदिं न कामाक्ष्या मनसि चरणौदौ तनुमहे जहन्नेतं नेतं परमिति परिद्यज्ययतिभिः कुसाग्रीयस्वान्तैः गुजलदिशनैः शास्त्रसरणो कवेश्यं का कामाक्षि ध्रुवमकृतगानां गिरिसुते किरामैदम्बर्यं बत्मं विजयते ऋतस्नानं शास्त्रामृतसरसि कामाक्षि नितरां ततानं वैसत्यं कलितरसमानन्दसुतया अलङ्कारं भूमेः मुनिजनमनचिन्मयमः भयोतेरन्धस्तं तव चरणरत्नं मृगयते मनोगेहे मोहोद्भवतिमिरपूर्णे मम मुघूगो दरित्राणि कुर्वन्दिनगरसहस्राणि गिरणैः विदत्तां कामाक्षि प्रसृमरदमो भञ्जनचनकक्षणार्थं सान्निध्यं जननिते। कवीनां चेतो वन्नगररुषिसम्पर्किविभुत श्रवन्ति श्रोतावत्पडुमुगरितं हंस करवैः दिनारम्भश्रीवन्नियतमरुणचायसुभगं मदन्धः कामाक्ष्याः स्फुरदुपदभङ्गेरुगयुगं सदा किं सम्पर्कात् प्रकृतिकठिनैना किमकुडैः तडैर्निहारात्रे अधिकमनुना योगि मनसा विपिन्दे सम्मोहं शिशिर यदि भक्तानभितृषाम् अदृश्यं कामाक्षी प्रकटयदि देपातयुकलं पवित्राभ्यामम्ब प्रकृतिमृतुलाभ्यां तव जिवे पादाभ्यां कामाक्षी प्रसवमभिबूदैः ससहितैः प्रवालैरम्भोजैः अभि च वनरवासव्रतदशाः सदैवारप्यन्ते परिचरित नाणाद्विजगणैः शिरादृश्य हंसैः कथमपि सदा हंससुलभं निरस्यन्ति जाड्यं नियतजडमत्यैकचरणम् अतो सव्याशङ्का सततमभि दोषाक्तिमलिनं वयोजं कामाक्ष्याः परिगसति पादाब्जयुकली